श्रीरस्तु नित्यमंगलानि भवन्तु श्रीरस्तु समस्ताः सन्मंगलानि भवन्तु कर्पूरनीराजनं दर्शयामि अनन्तरं शुद्धाचमनीं समर्पयामि श्रीमाधमहेश्वर्याम्बिका प्रार्थदेवता देव्या नमो नमः प्रार्थनमस्कारान् समर्पयामि अनेन नुडाक्षेद्धारा देवता देव्याय नमो नमः नुडाक्षेद्धारा देवता देव्या नमो नमः प्रार्थनमस्कारान् समर्पयामि हरण पार्वतीपते सर्वेषां गोत्राणां अस्मिन् ग्रामे संस्थितानां ब्राह्मणादि जातुर्वर्णानां व्याधि चोर दुर्भिष्ट अतिवृष्ट अनावृष्ट द्वारा मोदकोण्डं मकृपा कटाक्ष सिद्धिरस्तु देवता देव्या नमो नमः आनन्दकर्दमस्यैव चिक्रेत इति विस्तृतः ऋषयश्च त्रयः पुत्राः स्वयं द्रेरेव देवता पद्मारुण पद्मपूरो पद्माक्षि पद्मसुम्भे पद्माम्भे स्वपद्माक्षे अनसौख्यं लभाम्यहम् अश्वदाय गोदायी धनदायी महाधने धनं मेत्युहतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यस्वाज विगोरधं प्रजानां भविष्यमाता आयुष्मन्तं करोतमहं चन्द्राभ्यां लक्ष्मीमेतानां सूर्याभ्यां श्रियमेश्वर्यं चन्द्रसूर्याग्निसर्वाभ्यां श्रीमहालक्ष्मी उपास्महे धनमग्निर्धनं भाजुः धनं सूर्यो धनं वसुः धनमिन्द्र बृहस्पतिर्वरुणं धनमश्नुते वैनदेय सोमं पिबतपुत्राः धनस्य सोमरावक्यं ददातु सोमने न क्रोधो न च मात्सर्यं न लोभो न शभामतेः भवन्तः कृतपुण्यानां भक्तानां श्रेयसोऽक्तञ्जपेत्सदा वर्षं तदेव भारतिभाभ्रस्य विद्युदाः रोहन्तु सर्वभेदानि जवब्रह्मत्पशोऽत्युः पद्मप्रिय पद्मनि पद्महस्ते पद्मालय पद्मदलाय दाक्षे विश्वप्रिय विष्णुमनोनुकूले पद्माद पद्मं महिषनि तत्स्वः आसा पद्मासनस्ता विपुलकटजरे पद्मपत्राय हताक्षे गम्भीरावर्तनाभे स्थानाभरणपतिः बृहस्पतिर्हत्रिय लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणे गानखजतैः स्नापिताः हेमकुम्भैः नित्यं सा पद्महस्तं सद्गृहे सर्वमाङ्गल्यैक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूत समस्तदेवनदां लोकैकदीपाङ्कुरां श्रीमन्मन्दगडाक्षलब्धविभवत् ब्रह्मेन्द्र गङ्गाधरां द्वां त्रैलोक्यकुटुम्बरीं धरस्यां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्भोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वतीः शैर्लक्ष्मणलक्ष्मी